ఆత్మీయ వైకుంఠం టీవీని చూడండి మరియు భవిష్యత్తులో మరిన్ని భక్తి లైవ్ ఈవెంట్లను కొనసాగించడానికి సభ్యత్వాన్ని పొందండి వైకుంఠం టీవీ భక్తి డిజిటల్ యూట్యూబ్ ఛానల్ని మీరు తెలుగు తమిళం హిందీ మరియు ఇంగ్లీష్ భాషలలో వీక్షించండి సదా మీ భక్తి సేవలో వైకుంఠం టీవీ ధన్యవాదాలు ततो युद्धपरिश्रान्तम् समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्या द्रष्टुमभ्यागतो रणम् उपगम्या ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षयं परमं शुभम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विवस्वन्तम् भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मि देवासुरगणान् लोकान् पाति गभस्तिभिः च ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रोद्धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या यस्विनो मरुतो मनुः वायुर्वह्नि निप्रजाप्राणा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्ति मा सुवर्णसदृशोभानुः हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भो त्वष्टा मार्ताण्डां शुमान् हिरण्यगर्भस्य तपनो भास्करो रविः पुत्रः शङ्खस्य व्योमनाधस्तमो भेदी रुग्यजुःसामपारगः घनवृष्टिरपां मित्रो विन्ध्यविधि प्लवङ्गमः आतपी मण्डली मृत्युः सर्वतापनः कविर्विश्वो महातेजाः रक्तः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः तो युद्धपरिश्रान्तम् समरे चिन्तया स्थितम् रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्या ब्रवीत्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाभाहो गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षयं परमं शुभम् गणमाङ्गण्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्तनमुत्तमम् रश्मिमन्तं समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् को हेश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रोद्धनदः कालो यमः सोमोह्यपाम्पतिः तरो वसवः साध्या यस्विनो मरुतो मनुः वायुर्वह्नि प्रजा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषागभस्ति सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भो त्वष्टा मार्ताण्डां शुमान् हिरण्यगर्भसि तपनो भास्करो रविः पुत्रः शङ्खः शिशिरनाशनः न्योमनाधस्तमो भेदी रुग्यजुस्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीधि आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते द्वादशात्मन नमः पूर्वाय गिरये పశ్చిమాద్రయేతి మీ ఆత్మీయ వైకుంఠం టీవీని చూడండి మరియు భవిష్యత్తులో మరిన్ని భక్తి లైవ్ ఈవెంట్లను కొనసాగించడానికి సభ్యత్వాన్ని పొందండి వైకుంఠం టీవీ భక్తి డిజిటల్ యూట్యూబ్ ఛానల్ని మీరు తెలుగు తమిళం హిందీ మరియు ఇంగ్లీష్ భాషలలో వీక్షించండి సదా మీ భక్తి సేవలో వైకుంపం టీవీ ధన్యవాదాలు